अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानामुपकाराय तस्मै पाणिनये नमः। नमो नमः। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि, भवतां सर्वेषां हार्दं स्वागतं व्याहृत्य एसएसबी प्री टेस्ट परीक्षायाः यूनिट 3 इत्यस्य ये प्रश्नाः आसन् व्याकरण अंशाः, तानेव प्रश्नान् अद्य आलोचयामि। किञ्चित् ससावधानं भवन्तः पश्यन्तु। इमे प्रश्नाः अवश्यम् उपकाराय कल्पन्ते। पश्यामः के प्रश्नाः परीक्षायाम् आसन्, पुनः तेषां प्रश्नानां समाधानमपि दीयते। अतः किञ्चित् सावधानैः भवद्भिः भाव्यम्। तर्हि तत्र प्रथमः प्रश्नः अस्ति, द टैप्स् आफ् सम्प्रदान, सम्प्रदानस्य प्रकाराः के, कति प्रकाराः सन्ति। तर्हि तत्र टैप्स् आफ् सम्प्रदानं भवति 3 इति करेक्ट् आन्सर् भवति। तर्हि एतस्य उत्तरं भवति 3। द मीनिंग ऑफ असूया इन क्रूध द्रुहेर्षासूयार्थानां प्रतीकोपः यं प्रतीकोपः। क्रूध द्रुहेर्षासूयार्थानां यं प्रतीकोपः इति सूत्रे असूया नाम किम् इति प्रश्नः। तर्हि असूया नाम भवति गुणेषु दोषाविष्करणम्, एतद् भवति सम्यक् उत्तरं। तत्र क्रोधः नाम अमर्षः, द्रोहः नाम अपकारः, ईर्ष्या नाम अक्षमा, असूया नाम गुणेषु दोषाविष्करणम् इति ग्रन्थोक्तिः। टैप्स् आफ् आभ्यंतर प्रयत्न, आभ्यंतर प्रयत्नः कतिविधः भवति। टैप्स् आफ् आभ्यंतर प्रयत्न, तर्हि आभ्यंतर प्रयत्नः सिद्धान्तकौमुद्याः अनुसारं यदि पश्यामः, तत्र आभ्यंतर प्रयत्नः भवति चतुर्विधः। स्पृष्ट, ईषत्स्पृष्ट, विवृत, संवृत भेदात्। तर्हि चत्वारः इति सम्यक् उत्तरं भवति। तदनन्तरं प्रश्नः अस्ति, टैप्स् आफ् संज्ञा अकार्डिंग टू पतञ्जलि, पतञ्जलेः मतानुसारं संज्ञा कतिविधा भवति, संज्ञायाः प्रकाराः के सन्ति। तर्हि संज्ञा भवति द्विविधा, महाभाष्यानुसारं संज्ञा भवति द्विविधा। तदनन्तरं प्रश्नः अस्ति, अनियमे नियमकारिणी का, अनियमे नियमकारिणी का भवति। संज्ञा, परिभाषा, अधिकार, विधि। तर्हि अनियमे नियमकारिणी भवति परिभाषा, परिभाषासूत्रस्य डेफिनेशन् भवति अनियमे नियमकारिणी परिभाषा। मोर फोर्सफुल अमंग दिस सूत्र इज, पश्यतु अत्र चत्वारि सूत्राणि सन्ति, परसूत्राणि, नित्यसूत्राणि, अन्तरङ्गसूत्राणि, अपवादसूत्राणि। तर्हि अत्र एका परिभाषा वर्तते, परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः। अनया परिभाषया एव अत्र उत्तरं दीयते। मोर फोर्सफुल, फोर्सफुल नाम सर्वेषु बलवत् सूत्रं किं भवति। तर्हि सर्वेषु बलवत् सूत्रं भवति अपवादसूत्रं। तर्हि एतत् सम्यक् उत्तरं भवति अपवाद। आदिरन्तेन सहेता हुइच संज्ञा लीड, आदिरन्तेन सहेता इत्यनेन का संज्ञा विधीयते। पश्यतु का संज्ञा इति अस्ति, तर्हि आदिरन्तेन सहेता इत्यनेन प्रत्याहार संज्ञा विधीयते। प्रत्याहार संज्ञा विधायकं सूत्रं भवति आदिरन्तेन सहेता। आङ् मर्यादा वचने कारकविभक्तेः प्रश्नः वर्तते। आङ् मर्यादा वचने इति सूत्रं कीदृशं सूत्रमस्ति। अधिकारसूत्रं, नियमसूत्र, विधिसूत्र, संज्ञासूत्र। तर्हि आङ् मर्यादा वचने इति संज्ञासूत्रं वर्तते। आङ् इत्यस्य कर्मप्रवचनीय संज्ञा भवति मर्यादायां, पुनः वचनग्रहणम् अभिविधौ इति अस्ति। तर्हि संज्ञासूत्रम् अस्ति। बलाहकात् विद्योतते इज एन एग्जाम्पल ऑफ व्हिच अपादान, अपादानस्य भेदत्रयमस्ति। तेषु बलाहकात् विद्योतते इति उदाहरणं कस्य अपादानस्य अस्ति। निर्दिष्टविषय, अपेक्षितक्रिया, बुद्धिपरिकल्पित, उपात्तविषय। तर्हि बलाहकात् विद्योतते इति उपात्तविषयस्य उदाहरणम् अस्ति। हेतु इज नॉट, पश्यतु प्रश्नः अस्ति, हेतु नास्ति। कः हेतु नास्ति। निर्व्यापार, कारण, द्रव्यादि साधारण विषय, सव्यापार। तर्हि हेतु इज नॉट इति एतस्य सम्यक् उत्तरं भवति सव्यापार। व्यापारवान् भवति करणं, न तु हेतु। क्रियामात्र विषय भवति करणं। तर्हि हेतु निर्व्यापार अस्ति, कारणम् अस्ति, पुनः द्रव्यादि साधारण विषयः अपि अस्ति। सतस्य व्यवहरति, हियर द कॉज ऑफ षष्ठी इज, सतस्य व्यवहरति, व्यवहरूपणोः समर्थयोः इति सूत्रं वर्तते खलु। प्रतिपदविधान षष्ठी अस्ति अत्र। तर्हि अत्र सतस्य व्यवहरति इत्यत्र कस्य अविवक्षा भवति इति अस्ति। करणत्वस्य, सम्प्रदानत्वस्य, कर्मत्वस्य, अधिकरणत्वस्य। तर्हि एतस्य सम्यक् उत्तरं भवति कर्मत्वस्य, कर्मणः अविवक्षा भवति, सतस्य व्यवहरति। टैप्स् ऑफ ध्रुव इन ध्रुवम् अपाय अपादानं, ध्रुवम् अपाय अपादानम् इत्यत्र ध्रुवस्य कति भेदाः सन्ति। हाउ मेनी टाइप्स ऑफ ध्रुव, ध्रुवं कतिविधं।
तर्हि ध्रुवस्य भेदाः सन्ति। अत्र द्वौ भेदौ स्तः चलम् अचलम् इति ध्रुवं द्विविधं भवति। अध्यास्ते वैकुण्ठं हरिः, हियर द्वितीया इज अप्लाइड बाय अध्यास्ते वैकुण्ठं हरिः। अत्र केन सूत्रेण द्वितीया विभक्तिः विहिता। बहवः छात्राः अधिसिंस्थासां कर्म इति वदन्ति, परन्तु लिखितवन्तः अपि, परन्तु एतत् अशुद्धमस्ति। अधिसिंस्थासां कर्म कर्मसंज्ञाविधानं करोति। प्रश्नः अस्ति द्वितीया विधानं केन सूत्रेण क्रियते, तर्हि कर्मसंज्ञाविधानात् परं द्वितीया विभक्तिविधानं करोति कर्मणि द्वितीया, तर्हि कर्मणि द्वितीया इति सूत्रं साधु भवति। यदि प्रश्नः भवति अध्यास्ते वैकुण्ठं हरिः इत्यत्र केन सूत्रेण कर्मसंज्ञा विहिता, तर्हि उत्तरं भविष्यति अधिसिंस्थासां कर्म। तदनन्तरं प्रश्नः अस्ति ईप्सितकर्म इज ईप्सितकर्म कतिविधं। तत्र ईप्सितकर्म कतिविधं पूर्वमपि वीडियो मध्ये कर्तृकारकं पश्यन्तु, तत्र भेदविषये उक्तमस्ति। पुनः कर्मकारकमपि पश्यतु, तत्र कर्मणः भेदाः उक्ताः। तर्हि अत्र कर्मणः भेदाः के सन्ति इति पृच्छ्यते। ईप्सितकर्मणः कति भेदाः, तर्हि ईप्सितकर्म भवति त्रिविधं भवति, 3 टाइप्स। आधार इन तिलेषु तैलं, तर्हि आधारः त्रिविधः इति वयं जानीमः, औपश्लेषिक, वैषयिक, पुनः अभिव्यापक। तर्हि तिलेषु तैलम् इति अत्र कीदृशः आधारः अस्ति। तिलेषु तैलम् इत्यत्र सर्वावयवत्वात् अत्र अभिव्यापक वर्तते। दिस आगम इज अप्लाइड इन अन्ते, परिभाषा प्रकरणस्य प्रश्नः अस्ति। आगम तत्र टित् कित् मित् इतेषां विषये उक्तमस्ति। कः आगमः अन्ते प्रयुज्यते, आगमः मित्रवत् भवति खलु, तर्हि अन्ते कस्य आगमस्य प्रयोगः भवति, तर्हि एतस्य उत्तरं भवति कित् आगमः। आदेः परस्य इज अपवाद अफ्, आदेः परस्य इति सूत्रं कस्य अपवादः अस्ति, अनेकाल्सित् सर्वस्य ङिच्च अलवन्त्यस्य स्थाने अन्तरतमः। तर्हि एतत् सूत्रम् अपवादसूत्रमस्ति अलवन्त्यस्य इति सूत्रस्य, तर्हि एतत् सम्यक् भवति उत्तरम् अलवन्त्यस्य। अधिकार इज नोन् वाय, पश्यतु अधिकारसूत्रम् अस्ति इति कथं ज्ञातुं शक्यते। तत्र पाणिनिना एकं सूत्रं प्रणीतं, स्वरितेन अधिकारः, स्वरितेन अधिकारः ज्ञायते। इदानीं चिन्तयतु धातोः इति अस्ति, धातोः सूत्रे एकः स्वरितसंज्ञा नाम स्वरितचिह्नम् अस्ति, तर्हि स्वरितचिह्नेन अधिकारसूत्रम् इति ज्ञायते। प्रत्ययः, परश्च, धातोः इति एतानि सूत्राणि स्वरितचिह्नयुक्तानि सन्ति, तर्हि स्वरितेन अधिकारः बुध्यते। तदनन्तरं प्रश्नः अस्ति द सम्बन्ध इन् राज्ञः पुरुषः इज, राज्ञः पुरुषः इत्यत्र कीदृशः सम्बन्धः अस्ति। तर्हि सम्बन्धः चतुर्विधः भवति इति वयं ज्ञातवन्तः। तत्र पतञ्जलेः मतानुसारं प्रायः शताधिकाः सम्बन्धाः सन्ति, परन्तु सामान्यतया सम्बन्धः चतुर्धा विभज्यते। स्थान्यादेश, जन्यजनक, अवयवयवी, स्वस्वामिभावसम्बन्धः। तर्हि अत्र राज्ञः पुरुषः इत्यत्र कीदृशः सम्बन्धः अस्ति, स्वस्वामिभावसम्बन्धः। एतेषामपि एकमेकम् उदाहरणं भवन्तः कमेण्ट् बाक्स् मध्ये लिखन्तु। देवदत्तः यज्ञदत्तं गमयति, हियर देवदत्त इज, देवदत्तः यज्ञदत्तं गमयति। अत्र देवदत्तः कीदृशः कर्ता अस्ति, शुद्धकर्ता, अनुक्तकर्ता, हेतुकर्ता, कर्मकर्ता। तर्हि एतस्य सम्यक् उत्तरं भवति हेतुकर्ता अथवा प्रयोजककर्ता इति उच्यते। देवदत्त अत्र हेतुकर्ता अस्ति। तर्हि एवं प्रकारेण अत्र व्याकरणस्य अंशाः आसन्। प्रायः 20 प्रश्नाः अत्र सन्ति, भवताम् उपयोगाय कल्पन्ते। अग्रे यूनिट 4 इत्यस्य अभिज्ञानशाकुन्तलं, भगवद्गीता, पुनः मेघदूतस्य के प्रश्नाः आसन्, तान् प्रश्नान् वयम् अग्रिमे कालांशे आलोचयामः। वस्तुतः बहु दीर्घं भवति वीडियो, तदर्थमेव किञ्चित् कृत्वा अहम् एतत् करोमि, येन भवतां कृते सौकर्यं स्यात्, भवन्तः अवलोकनं कर्तुं पारयन्ति। अतः चिन्तयामि मम प्रयासः सर्वेषां परीक्षार्थिनां कृते अवश्यं लाभकारकः भविष्यति, सर्वे परीक्षार्थिनः उपकृताः भविष्यन्ति इति धिया मदीयः प्रयासः वर्तते। यदि भवन्तः इच्छन्ति तर्हि कृपया भवतां प्रतिपुष्टिं यच्छन्तु कमेण्ट् बाक्स् मध्ये, पुनः परीक्षार्थिनां कृते एतत् प्रेषयन्तु, येन सर्वेपि उपकृताः भवेयुः।
सर्वेभ्यः पुनः पुनः शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। पुनर्मिलामः।